योर्मध्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्ने पाहि प्राणानां ग्रन्थिर्शिरुद्धोमा विशान्तकः तेनान्येन आभ्यायस्व। नमो रुद्राय विष्णवे मृत्युर्ने पाहि। ॐ शान्तिः शान्तिः शान्तिः। अग्नाविष्णो षडोषसे मावर्षन्तु वाङ्गिरः युन्नैर्वाजे विरागतं वाजश्च मे प्रसवश्च मे पुश्च मे जरा च म आत्मा च मे धनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे वरोगुंश च मे शरीराणि च मे ज्येष्ठ्यं च म आधिपत्यं च मे भङ्गिश्च मे भामश्च मे मश्च मे भ्वश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भस्मा च मे द्राव्या च मे वृद्धं च मे वृद्धिश्च मे सप्तिं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे कृषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे च निःशमानं च मे सूक्तं च मे सुकृतं च मे विद्धं च मे वेद्यं च मे विष्णुश्च मे इन्द्रश्च मे अश्विनौ च मे इन्द्रश्च मे मरुदश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे लक्ष्मीश्च मे दाभ्यश्च मे अधिपतिश्च मे उपागुंसुश्च मे अन्तर्यामश्च मे इन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च मे आग्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऋतुग्रहाश्च मे दिग्ग्राह्याश्च मे ऐन्द्राग्न्यश्च मे वैश्वदेवश्च मे मरुद्वतीया आश्च मे माहेनि त्रिपादस्यामृतं दिवि मुखं किमस्य कौ बाहो बाहूरूपादावुच्येत ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यकृतः ऊरूतरस्य यद्वैश्यः पद्भ्यागुं शूद्रौ अजायत चन्द्रमा मनसो जातः चक्षोः अजायत रुपादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्राद् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अधिवजन्यदास्ते धाता पुरस्ताद्यमुगादहार शक्रः प्रविद्वान् प्रतिशस्तसहस्रः तमेवं विद्वान् अमृतैको भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाहं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्तस्विश्वमुपजीवति मदिं विश्वश्राग्नेश्वरं शाश्वतकं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यच्च किञ्चिच्जगत्सर्वं दृश्यते सूर्यतेऽभिव अन्तर्बहिश्च तत्सर्वं रां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनपकामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणहम् अश्वगोर्वां कृतमत्यां प्रभासां यशसाज्वलन्तीं श्रियं लोके देवदत्तामुदारां तां पद्मिनीमीं शरणमहं प्रवर्ते अलक्ष्मीं मे नश्यतां त्वां रणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुधन्तो मायान्तरायाश्च भाग्या अलक्ष्मीः उपैर्मां देव सह कीर्तिष्टमणिनाशः प्रादुर्भूतोऽस्मि रास्यस्मिन् कीर्तिमृत्।